गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम अहमजानि गर्भधमा त्वमजासि गर्भधम्मा गायत्री त्रिष्टुभ्यगत्यानिष्टुपङ्क्त्या सह बृहत्युष्णिया ककुशोचिभिः सम्यन्तु त्वा द्विपदायाश्च तुक्पदाः त्रिपदायाश्च खट्पदाः विच्छन्दायाश्च सच्छन्दाः सूचिभिः सम्यन्तु त्वा सह स्तोमाः सह छन्दस आवृतः सह प्रमारिकयः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्य धीरा अन्वालेभिरेरधियो नरस्मिन्ना जजाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकान्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो जगने गृह्णवन्ति विदधे खुदे